अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छेययोतयोरुकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगस्य निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यति। ज्ञेयः स नित्यसन्न्यासी यो न दृष्ट्विद काङ्क्षति निर्बन्धो हि महाबाहो सुखं बन्धात् प्रमुच्यते। शाङ्ख्ययोगो पृथग्बालाः प्रविदन्तन पण्डिताः एकमप्यासितः सम्यक् उभयोर्विन्दिते फलं यस्याङ्ख्यैः प्राप्यते स्थानं तज्जोगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि निलिप्यते। नैव किञ्चित् करोमीति यत्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्वन् गस्यन् स्वपन् स्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरेन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले शक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैवं सुकृतं विभुः अज्ञेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु ततज्ञानं येषां नासितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तन्निष्ठात्परायणः गच्छन् च पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्रह्मणे गविहस्तिनि सुनिचैव स्वपाक्ये च पण्डिताः समदर्शनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितिं मनाः। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। स प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियन् स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्माणि स्थितः। बाह्यस्पर्शेष्वसक्तात्मा विञ्जत्यात्मनि यशुकं स ब्रह्मयोगयुक्तात्मा सुखमक्षुतमश्नुते। ये हि स्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्तः सुखी नरः योऽन्तः सुखोऽन्तरारामः तदान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैतायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मवान्। स्पर्शान् कृत्वा बहिर्व्याहुन् चक्षुक्षैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नास्याभ्यन्तरचारिणौ यतीन्द्रियमनोबुद्धि मुनिर्विक्षोभपारायणः विगते छाय भयक्रोधो यक्षता मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञातिमां शान्तिमुच्यते। अथ पञ्चमोऽध्यायः। ओं तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम अथ पञ्चमोऽध्यायः। जय श्रीकृष्ण। हरे कृष्ण